अस्माकं तयोः परमव्योमः भवति चिदाकाशः, परमाकाशः। स्थूलाकाशः, सूक्ष्माकाशः और चित्ताकाशः, चिदाकाशः, परमाकाशः पंचमः। तत्र षड्गुण्यानां ज्ञानेश्वर्य बल इच्छा इत्यादीनां बल वीर्यादीनां प्रसरः स्वाच्छन्द्यात् देशतागता स्वकर्म निरतैः सिद्धैर् वेद वेदांत पारगैः अनेक जन्म संतान निशेषित कषायकै क्लेशेन महता सिद्धेर अंतरायातिकै क्रमा संख्या विधि विधानज्ञे सांख्यै संख्यान पार्गे। संख्या विधि गताध्याये व्याख्याता। ईदृशेभ्यः प्रत्याहृतेन्द्रियग्रामैर्धारणाध्यानशालिभिः योगैः समाहितैः शश्वतक्लेशेन यदवाप्यते अच्छिद्रा पंचकालज्ञा पंचयज्ञ विचक्षणा पूर्णे वर्षशते धीरा प्राप्नुवन्ति तदञ्जसा। पंचकालज्ञैः पंचयज्ञेषु ये विचक्षणाः भवन्ति, ये अच्छिद्राः, येषां पंचकाले इज्जा अभिगमन अर्चा स्वाध्याय योग स्वाध्याय वा एवं पंचकालेषु येषां छिद्रं न भवति, अर्थात् तत्र व्यवधानं न भवति। पंचयज्ञ विचक्षणा पंचभूत अतिथि देव ऋषि इत्यादि यज्ञेषु ये विचक्षणाः सन्ति, तैः एकवर्षपर्यन्तं कर्मणाम् अनुष्ठानेन यत् फलं प्राप्यते तत् अंजसा केन प्राप्यते? यैः इंद्रियग्रामाणां प्रत्याहारपूर्वकं धारणाध्यान द्वारा योगैः समाहिते शश्वतक्लेशेन यदवाप्यते तदेभ्यः अंजसैव प्राप्यते। पुराणम् आकाश सर्वस्मान् परमध्रुवां यत्पदं प्राप्य तत्त्वज्ञां मुच्यन्ते सर्वबन्धनैः सूर्यकोटिप्रतीकाशा पूर्णद्विद्युतसन्निभा यस्मिन् पदे विराजन्ते मुक्ता संसारबन्धनैः इन्द्रियच्छिद्रविधुरा द्यूतमाना सर्वतः अनिश्यन्दा अनाहारा षड्गुण्यतनवोमला एकान्तिनो महाभागा यत्र पश्यन्ति नौ सदा क्षपयित्वाधिकारान् स्वान् शश्वतकालेन भूयसा वेदसे यत्र मोदन् शंकरा सपुरंदरा सूरयो नित्य संसिद्धा सर्वदा सर्वदर्शिनः वैष्णवं परमं रूपं साक्षात् कुर्वन्ति यत्र ते अष्टाक्षरैकसक्तानां। नारायण अष्टाक्षर मंत्रे द्विषड कारणरतात्मनाम् अष्टाक्षरैक संयते सक्ताः अष्टाक्षर जपस्य जपे निरताः यद्वा द्विषड कारण द्वादशाक्षरस्य जपे निरताः षडक्षर प्रसक्ताः षडक्षर द्विविधा वर्तते। एकस्तु राम षडक्षरः वर्तते, अपरः भवति सहस्रार सुदर्शन षडक्षरम्, अपरः भवति ओम पूर्वकं विष्णवे नमः। एवं त्रिविधं भवति षडक्षर। तेषु प्रसक्तानां प्रणवासक्तिचेतसः ये विरक्ताः केवलं प्रणवैकशरणाः प्रणवमात्रं जपन्ति सक्तचित्तानां तारिका निरतात्मनां। ये ताराः एक ताराः अनुताराः ये अस्य प्रसंगः अग्रे आगच्छति। अनंत विगेह शयना विश्वक्सेनादयो मलाः मदाज्ञाकारिणो यत्र मोदन्ते सकलेश्वरा तत्र दिव्य वपुः श्रीमान् देवदेवो जनार्दनः अनंत भोगपर्यंके निषण्णः सुखभोज्वले विज्ञानैश्वर्य वीर्यस्थैः शक्तितेजो बलोल्वणैः आयुधैर्भूषणैर्दिव्यैरद्भुतैः समलंकृता पंचात्मना सुपर्णेन पक्षिराजेन सेविता। सारूप्यं ईयुषा साक्षात् श्रीवत्सकृतलक्ष्मणा सेनान्या सेविता सम्यक् विषक्सेनेन दीप्यता क्षेमाय सर्वलोकानाम् आध्यानाय मनीषिणां तत्रे किलबन्धानां रूपदानाय योगिनाम् आस्ते। तत्र एवं विधे अस्मिन्
अस्मिन् क्षीरसागरे नारायण श्रीमान् वासुदेवः सनातन आस्ते। सुकुमारः तस्य लक्षणानां अत्र निरूपणं भवति। सुकुमारः युवादेय श्रीवत्सकृतलक्षणः चतुर्भुजो विशालाक्ष किरीटी कौस्तुभं महत् वहन् हारनूपुरकेयूर काञ्चीपीताम्बरोज्ज्वलः वनमालां दधद्दिव्यां पञ्चशक्तिमयीं परां सर्वावयवसम्पन्न सर्वावयवसुन्दरः राजराजोऽखिलस्यास्य विश्वस्य परमेश्वरः कान्तस्य तस्य देवस्य विष्णोः सद्गुणशालिनः इत्थं लक्षणवतः विष्णोः अहं दयिता। आदौ भगवन्तं नारायणं निरूप्य तस्य वर्णनं कृत्वा स्वयम् इदानीं महालक्ष्मी भगवती कथयति, अहं सदा तस्य ज्ञानानन्दमयी परा तस्य भगवतः दयिता अस्मि। अनवद्यांगी नित्यं तद्धर्मधर्मिणी ईश्वरी सर्वभूतानां पदमाक्षी पद्ममालिनी शक्तिभिः सेविता नित्यं सृष्टिस्थित्यादिभिः सदा द्वात्रिंशतासहस्रेण सृष्टिशक्तिभिरावृता वृता तद्वृत्तिगुणाभिश्च दिव्यशक्तिभिः ततश्च द्विगुणाः चतुष्षष्टि शक्तिभिः पूर्ण संगति शक्तिभिः नायिका सर्वशक्तीनां सर्वलोकमहिषी देवदेवस्य सर्वकामदुघा विभो तुल्या गुणवयोरूपैर्मनप्रमथिनी हरे तैतैरनुगुणैर्भावैरहं देवस्य शर्णिणः करोमि सकलं कृत्यं नित्यं तद्धर्मधर्मिणि साहमङ्के स्थिता विष्णुर्देवदेवस्य शर्णिणः लालिता तेन चात्यत्र सामरस्तमुपयुषि कदाचित् सर्वदर्शिन्य कृपा मे स्वयमुदगता क्लिश्यन्ति प्राणिनो दृष्ट्वा क्लिश्यन्तः प्राणिनो दृष्ट्वा संसारज्वलनोत्तले कथन्नुमे भविष्यन्ति दुःखोत्तीर्णा सुगोत्तरा संसारपरसीमानम् आप्नुयुर्मां कथन्नु इति साहमन्तकृपाविष्टा देवदेव ममो उच्युतं भगवन् देवदेवेश लोकनाथ मम प्रिय सर्वदे सर्वमध्यान्त सर्वोत्तराच्युत गोविंद पुंडरीकाक्ष पुराण पुरुषोत्तम दुस्तरापार संसार सागरोत्तारकारण व्यक्ता व्यक्त कालज्ञ कृप्त भाव चतुष्टय वासुदेव जगन्नाथ संकर्षण जगत प्रभु प्रद्युम्न सुभग श्रीमन् अनिरुद्ध पराजिता नाना विभव संस्थान नाना विभव भाजन दिव्य शांतोदितानंद षाड्गुण्योदय विग्रह स्फुरद्गीडकेयूर हारनूपुर कौस्तुभं पीतांबर महोदार पुंडरीक निवीक्षण चतुर्व्यूहे चतुर्मूर्ते शरदिन्दीवरद्युते आभिराम शरीरेश नारायण जगन्मय अमीहि प्राणिना क्लेशसागरे क्लेशानां वर्णनं पुरागतः अविद्यास्मिता रागद्वेषादिक्लेशाः उत्तार प्राणिनामस्मात् कथं चिन्तयसि प्रभो इत्युक्तो देवदेवेश स्मयमानो ब्रवीदिदम् अरविन्दासने देवी पद्मगर्भः सरोरुहे उत्तार हेतवो अमीमुपाया विहिता मया कर्म सांख्य तथा योग इति शास्त्र व्यवस्थया तेषाम् उद्धाराय मया पुरा कर्मयोगः निष्काम कर्मयोगः द्वितीय सांख्ययोगः तृतीयः योगः तत्र अष्टांग योग इति पुरा व्याख्यातं शास्त्र व्यपाश्रया प्रत्यवोचमहं देवम् इत्युक्ता पुरुषोत्तम देवदेव न ते शक्या कर्तुं इदानीम् येषाम् अनुष्ठानं न शक्यते प्रायशः सर्वो जनाः अशक्तः अस्ति एतेषाम् अनुष्ठाने कालो हि बलयन्नेव स्वतन्त्रो भवदात्मका ज्ञानसत्त्वबलच्चैषाम् आयुश्च विनिकृन्दति तस्य अशक्तता हेतुः कालो हि कलयन्नेव स्वतन्त्रो भवदात्मका उक्तं यत् कलौ किं भवति कर्माणि किं कालः ग्रसति तत्क्षणात् कर्माण्यनुष्ठीयमानानि कालो ग्रसति तत्क्षणात् यत् किमपि कलौ अनुष्ठीयते तत् कालः तत्क्षणात् ग्रसति अर्थात् फलाय न प्रसवति अंतःकरण संस्था ही वासनादु स्थूले ज्ञानमपि नास्ति सत्त्वमपि रसति उपाय आयुश्च विनिकृन्तति बलम् अपि स्वल्पं भवति अंतःकरण संस्था ही वासना अनेक विधा वासना अंतःकरण तत्तत् कालवश प्राप्य यातयन्ति शरीरिणः
उदासीनो भवानेव प्राणिना कर्म कुर्वतां तत्तत्कालानुकूलानि फलानि प्रयच्छन्ति तेन त्वं बत संरब्ध बत महत्कष्टं संरब्ध प्राणिना पालयिष्यसि प्रब्रूहि तमुपायं मे प्रणताये जनार्दन। ये भगवती महालक्ष्मी साक्षात् भगवन्तं जनार्दनं पृच्छति। इत्युक्त प्रत्युवाचेदं भगवान् कुतस्मयन्निव सरोरुहे विजानीषे सर्वे सर्वमेवात्मनो। तो अदो पृष्ठत्वेन भगवती महालक्ष्मी वर्तते। भगवान् ताम् उच्छ्रयित्वा प्रशंसापूर्वकं ज्ञापयति मम हृदयस्थं सर्वं त्वं जानाति। मां तु जिज्ञाससे देवी तथापि शृणु भामिनी उपायाश्चाप्यपायाश्च शास्त्रीया निर्मिता मया। उपायापि मया निर्मिता अपायाः अपि मया निर्मिता विहिता च उपायास्ते निषिद्धाश्चेतरे मता। उपायाः विहितानां कनुष्ठानं भवति उपायः अविहितानां भवति अपायः। अपायः भवति दूरीकरणम् उपायः सन्निधि हेतुः। अतो नयन्त्यपायाश्च य एनान् अनुवर्तते। अपायान् अनुवर्तमानः दूरं गच्छति परां गच्छति उपायान् अनुसृत्य अनुमुख्यं भवति निकटं आयाति। ऊर्ध्वं नयन्त्युपायास्ते य उपायाय असत्यागी उपायापाय सत्यागी मध्यमा वृत्तिमाश्रिता मामेव शरणं प्राप्य मामेवान्ते समुष्णिते षडंगम तमुपायं च शृणु मे पद्मसंभवे। तो ये अपायम अपि एकान्ततः अपायान् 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 त्यक्तुं न समर्थाः उपायांश्च ये आसादने उपायानां च आसादने ये समर्थाः तेषां कृते शरणागति मार्गः भगवती भगवान् नारायणः महालक्ष्म्यै शरणागति मार्गम् उपदिशति। श्रीमद्भागवतेऽपि नातिसक्तः नातिग्रस्तानां कृते भक्तिमार्गः प्रशस्तम् इति लिखितम्। ये मम ध्वनि आयाति रामसलाई महाभाग? सम्यक है, बहुत सम्यक आयाति संपदा आयाति। तो षडंगम तमुपायं च शृणु मे पद्म संभवे। ये षडंगम आनुकूलस्य संकल्पः प्रतिकूलस्य वर्जनम रक्षिष्यति विश्वासो गोप्तत्व वर्णन तथा आत्मनिक्षेप कार्पण्ये षड्विधा शरणागतिः। ये सर्वेभ्यः ज्ञातं स्यात्। इदानीम् एकैकं कृत्वा निक्षेपितस्य किं संपदा हे भगवान् आत्मनिक्षेप कार्पण्ये आत्मनिक्षेपः भवति तवास्मि सकृदेव प्रपन्नाय तवास्मि इति च याचते। यद्वा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्यो प्रिया प्रियायार्हसि देव सोढुम् इत्येव आत्मनिक्षेप अग्रे परिभाष्यते। आत्मनिक्षेपः किं तत्परि अस्मिन् महालक्ष्मी तंत्रे साधारणेभ्यः विशिष्टाद्वैतावलम्बिभिः अन्यत्र पाञ्चरात्रागमे यथा एतेषां परिभाषा वर्तते तस्मात् किञ्चित् भेदः वर्तते। तत् सूक्ष्मेक्षिकया एव भेदः अधिगन्तुं शक्यते। षड्विधा शरणागति कंठस्थं करणे आनुकूल्यस्य संकल्प प्रातिकूल्यस्य वर्जनं रक्षिष्यसि इति विश्वासः गोप्तृत्व वर्णनं तथा आत्मनिक्षेप कार्पण्ये एवं मां शरणं प्राप्य वीतशोक भयक्लमः निरारंभो निराशीश्च निर्ममो निरहंकृतिः मामेव शरणं प्राप्य तरेत भवसागरम्। तो एवं मां मम शरणं प्राप्य वीतशोकः भयः क्लमः एभ्यः विरहिताः निरारंभः आरंभः नारंभः नारभेत् क्वचित् इति नियमः वर्तते। यस्य सर्वे समारंभा काम संकल्प वर्जिता इति वा निरारंभा। निराशीः किमपि यस्य आकांक्षा नास्ति निर्ममः ममत्वं नास्ति पुत्र वित्त दारगृह कुटुंबादिषु निरहंकृतिः कर्तृत्वमपि यस्य नास्ति इत्थं भूतः एवं भूतः यः अधिकारी पुरुषः माम उपसन्नाः तस्य मामेव शरणं प्राप्य तरेत संसार सागरम्
एव नाम अन्येषां व्यावर्तनपूर्वकं यः मम शरणागतः तः स संसारसागरम् उत्तरति मामेव ये प्रपद्यन्ते मायाम् एतां तरन्ति ते इत्यादि। सत्कर्मनिरता शुद्धा सांख्ययोगविदस्तथा नारहन्ति शरणस्थस्य कला कोटितमीमपि। पुरा यत् सांख्य योग सत्कर्मणां विहितानाम् अनुष्ठानं यत्किमपि प्रोक्तं तत् सर्वम् अस्य शरणागतेः कोटितमामपि कलां नार्हन्ति। अर्थात् शरणागत्या भगवत शरणागत्या सांख्य योग और विहित कर्मणाम अनुष्ठान जन्यम पुण्यम अंजसैव प्राप्यते इति तस्य वचः श्रुत्वा देवदेवस्य शार्ङ्गिणः प्रीताहम् अभवं शक्र तदिद वर्णितत्तव। इन भगवता नारायणस्य मुखारविन्दात् भगवती महालक्ष्मी एवं शरणागतिरहस्यम् अधिगतवती। अत्र शक्रः महालक्ष्मीं भगवतीं प्रसाद्य अनुष्ठानादिभिः यदानीं भगवती साक्षात् तस्य पुरतः आविर्भूता भगवतीं पृच्छति। भगवती इन्द्राय एनं रहस्यं ज्ञापयति। इन्द्रश्च दुर्वाससः शापात् यदानीं भ्रष्टः तदानीम् इन्द्रः भगवतीं प्रसादयति। श्रियः भ्रष्टः तदानीं भगवतीम् आराधयति। एनं वृत्तान्तं भगवान् अगस्त्यः नारदः अगस्त्याय उक्तवान्। अगस्त्यः स्व अनसूया अत्रिः अनसूया स्व भार्यायै ज्ञापयति इत्यस्य ये अस्मिन् व्यूहः वर्तते महालक्ष्मी तंत्रे। शक्रः कथयति देवप्रिये महादेवी नमस्ते पंकजासने आनुकूल्यादिकं भाव मम व्याचक्ष विस्तरात्। ये आनुकूल्यस्य संकल्पं यत् प्रोक्तं तत् किम्? आनुकूल्यम् इति प्रोक्तं सर्वभूतानुकूलता। तत्र भगवता सर्वभूतानुकूलता। यदि सर्वेषाम् अद्वेष्टृत्वादि प्रतियोगी आनुकूल्यं सर्वभूतानाम् अनुकूलता अन्तःस्थिताः सर्वेषां भावानाम् इति निश्चयात्। अन्तःस्थिताहं सर्वेषाम् अहं नाम भगवान् सर्वेषाम् अन्तःस्थिताः इति अनेन भावेन सर्वेषां भूतानाम् अनुकूलता भवति आनुकूल्यम्। मय्येव सर्वभूतेषु यानुकूल्यं समाचरेत् तथैव प्रातिकूल्यं च भूतेषु परिवर्जयेत्। यथा अहं सर्वभूतेषु स्थित्वा तेषाम् अनुकूलः। कथम् अनुकूलः? ईश्वर सर्वभूतानां हृद्देशे अर्जुन तिष्ठति मायया किम् अग्रे किमस्ति रामसाई महाभाग? ईश्वर सर्वदेशानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि माया। यन्त्रारूढानि स्वमायया तान् भ्रामयामि जनान् इत्येव आनुकूल्यं। तो सर्वो जनः यथा ये किं भवति ये अपि वर्तते आन् यथा भगवतः सर्वे जनाः अनुकूलाः भगवान् च सर्वेषाम् अनुकूलः तद्वत् सर्वभूतेषु मां सर्वभूतान्तर्गतः अहमस्मि अन्तर्यामितया स्थितः इति भावयन् सर्वेषां भूतानां सर्वभूतेषु आनुकूल्यं समाचरेत् और प्रातिकूल्यं परिवर्जयेत्। त्यागो गर्वस्य कार्पण्य श्रुतिशीलादि जनमनः अंग सामग्री संपत्तिरशक्तिरपि कर्मणाम् अधिकारस्य च सिद्धिर्देशकालगुणक्षयात् उपाया नैव सिद्ध्यन्ति यपाया बहुलास्तथा इति ते गर्वहानिस्तद्दैन्यं कार्पण्यम् उच्यते। ये प्रतिकूलस्य संकल्प आनुकूल्यस्य संकल्प प्रातिकूल्यस्य वर्जनं स्पष्टं जातम्। स्पष्टं भवति। जी स्वामिप्रदाय। कार्पण्यं भवति गर्वस्य त्यागः। गर्वः कथम् आयाति? श्रुतशीला जन्मना श्रुतेन शीलेन जन्मना अहं उत्कृष्टोऽस्मि तत् गर्वः यत् आयाति श्रुतेन अध्ययनादिभिः शीलेन जन्मना
तस्य त्यागः भवति कार्पण्यम्। अंगसामग्र्य संपत्ति असंपत्तिरशक्तिरपि कर्मणाम् अधिकारस्य च सिद्धिर्देशकाल गुणक्षयात् उपाया नैव सिद्ध्यन्ति ह्यपाया बहुला सता कार्पण्यं किमर्थं स्यात्। ये सर्वो जनाः मदन्तु शोभायै इत्येव वैदिकेषु लिखितं। मदन्तु शोतो मदः आयाति यक्षन् अमी मदन्तय्यव प्रियाय धूषत इत्यादि मन्त्रेषु तो तत्र कार्पण्यस्य किं प्रयोजनं। कार्पण्यं तर्ह्येव भवति आदौ सत्कर्मसु अधिकारः नास्ति। अधिकारस्य च सिद्धिः उपायाः कथं न सिद्ध्यन्ति। यदि उपाये प्रसक्तः उत्तमाधिकारिणः उपायेन भगवत्प्राप्तिं करोति। अधिकार उपाये अधिकारः कथं न सिद्ध्यन्ति यतोहि अधिकारः नास्ति। संस्कारादिभिः अर्थित्व सामर्थ्यादि वैकल्येन अधिकारः न अवशिष्टः। अधिकारस्य च सिद्धिर् देशतः कालतः गुणः इत्येषु क्षयः भवति। तेन अधिकारः न सिद्ध्यति, उपाया न सिद्ध्यन्ति। तो किमर्थं दर्पः गर्वः किमर्थं करणीयम्। अपायाः बहुलाः सन्ति। अपायाः ये किं विरुद्धाचरणं यद् भवति तेषां बाहुल्यं भवति कलौ इति या किं वर्तते तत्र कलिना धर्ममित्रेण साधनं भस्मसात् कृतम् इति या गर्वहानि। तो एवं विचारयन् एवं उपाये विषये गर्वः न भवति, अपाय विषये दैन्यं न भवति। अतएव गर्वहानिः दैन्यं तस्य नाम कार्पण्यम्। इति आत्मनिक्षेप कार्पण्ये कृपणाः भवति। तत्र अस्माकं प्रवचनम् अभूत् क्व अमरकण्टके भवान् आसीत्। जी स्वामिपाद जी। शरणागति इत्यस्य मया किञ्चित् तत्र श्रोतॄणां भागवतं भवति स्म। तत्र कार्पण्यम् इति दैन्यं तस्य तत् वैष्णवमतानुसारि पाञ्चरात्रागमे कार्पण्यं यथा परिभाषितम्। कृपणाः एकः दीनाः पक्षी पर्वत अस्य वृक्षशाखायां स्थिताः तस्मै कृतः शेनम् अवलोकयति। जी सचान इति कृत्वा तो सा अतीव दैन्यं कातरः भूत्वा ईश्वर आकारयति। तस्य सर्पावतारः अपि केचित् सुभक्तेषु नाम भवति। और तस्य भिया यदानीम् उड्डीनम् इच्छति उड्डयितुम् उड्डयनम् अस्य तुमुन् कथं भविष्यति उड्डयितुम् इच्छति तदानीम् एकः व्याधः शरम् अनुसन्दधाति। ईश्वरः भुजङ्गाकृतस्य कार्पण्येन विद्रुतः ईश्वरः भुजङ्ग अर्थात् सर्वरूपं धृत्वा तं बधिकं दशति। तस्य च शरः सन्धानं तस्य किं भवति लक्ष्यं तस्य तस्य पक्षिणः उपरि शरं सन्दधाति स्म। सशरः उपरि शानं मारयति, श्यानं वेधयति। एवं तस्य नाम मया कार्पण्यं भवति इति प्रोक्तं। तत् भक्तिशास्त्रानुसारि। अस्मिन् महालक्ष्मीतन्त्रे कार्पण्यं नाम गर्वहानिः। गर्वः किम् अधिकारे यत्र उपायनिष्ठया यत् गर्वः भवति तस्य परित्यागः। तो अपायानां बाहुल्यात् उपाये निष्ठितस्य अपि गर्वः न करणीयम् इत्येव अत्र कार्पण्यम्। अच्छा, प्रातिकूल्यस्य वर्जनात् रक्षिष्यति इति विश्वासः। अत्र किञ्चित् भेदः वर्तते। ईशितव्य संबंधात्
संबंधाद अनिदप्रथमादपि रक्षिष्यति अनुकूलान् इति या सुदृढ़ा मति। ईशि ईशितव्य संबंधे सति स्वामी स्वामिचरणाः अवगमन यत् गीतायां कार्पण्यदोषोपहतः स्वभावात् तस्य पृथक् व्याख्यानं भवति। कार्पण्यदोषः भवति। कार्पण्यं नाम आत्मनः संकोचः। अन्यथा स्वभावत्वम्। अच्छा अच्छा। तत्र कार्पण्यदोषापहतः स्वभावः। पृच्छामि त्वां धर्मसम्मूढचेता। तत्र कार्पण्यं पुरा परिभाषितम्। जी जी। न च शक्नोमि अवस्थातुं भ्रमतीव च मे मनः गाण्डीवः संसृते हस्तात् त्वच्चैव परिदह्यते। ये न योत्स्य विषाद एव कार्पण्यं। तत्र युद्धस्थाने विषादः तर्ह्येव भवति यदि आत्मनि अन्यथा बुद्धिः भवति। जी जी। कर्तव्यस्थाने कर्मस्थले यदि कर्मसु वैमुख्यं भवति तदैव कार्पण्यम्। जी जी। क्लैव्यं हृदय दौर्बल्यं तत्सर्वं कार्पण्यपर्याय। अत्र कार्पण्यं नाम गर्वाभावः। जी जी। तत्र तादृशं कृपणतायाः भावः कार्पण्यं। जी जी। कृपणः भवति प्रायशः यः क्षुद्राशयः भवति कृपणः। जी जी। आत्मनः ये महानित्यशुद्ध बुद्ध मुक्त स्वभावं यद्वा आत्मनः दाक्षिण्यं तत्तत् वर्णानुकूलम् अर्जुन पक्षे तद् भविष्यति। अर्जुनस्य क्षत्रियेषु अन्यतमत्वात् तस्य स्वभावः भवति किं तेजः धृतदाक्षं युद्धे चाप्यपलायनं दानम् ईश्वरभावश्च। जी जी। ईश्वरभावः तद्भवति तस्य स्वभावः। अत्र कार्पण्येन दोषेण तस्य स्वभावः अपहतः। इदानीं सः भिक्षां मटितुम् इच्छति। परधर्मम् आसादितुम् इच्छति। ईशितेशितव्य संबंधात् अनिद प्रथमादपि ये भवतां पार्श्वे ग्रन्थः वर्तते नहीं अत्र कश्चित् मन्ये मुद्रण त्रुटिः वर्तते। रक्षिष्यति अनुकूलान् इति या सुदृढ़ा मतिः सविश्वासो भवेत् शक्र सर्वदुष्कृतनाशन करुणावान् अपि व्यक्त शक्त स्वाम्यपि देहिनाम् अप्रार्थितो न गोपायेत्। एतत्र लिखितं रक्षापेक्षामपेक्षते। अप्रार्थितो न गोपायेत् इति तत्प्रार्थनामतिः गोपायिता भवेत्येव गोप्तृत्ववर्णनं स्मृतम्। अच्छा, गोप्तृत्ववर्णनं पृथक् वर्तते। ईशितव्यसंबन्धात् स्वामिसेवकभावात् यत् यथा स्वामिनः सेवकाः रक्षितव्यः रक्षः भवति। आश्रयदातुः रक्षः भवति। तो तद्वत् अनुकूलान् रक्षिष्यति अनुकूलान् इति पुरा यत् अनुकूलस्य प्रातिकूल्यस्य वर्जनात् आनुकूल्यस्य प्रवर्तनात् ईश्वरे और आत्मनः ईशितव्य संबंधात् संबंध स्वीकारात् या दृढ़मति भवति नूनं भगवान् मम रक्षां करिष्यति इति यः विश्वासः तस्य नाम भवति रक्षिष्यति इति विश्वासः। अप्रार्थितो न गोपायेत् रक्षिष्यति इति विश्वासः गोप्तृत्ववर्णे तथा गोप्तृत्ववर्णं भवति। अप्रार्थितः इदानीम् ईश्वरे वैषम्य नैर्घृण्यं न भवति। ईश्वरः जानाति सर्वज्ञत्वात् सर्वेपि प्राणिनः स्वस्वकर्मानुरूपं सुखं दुःखं वा अनुभवन्ति। तो ईश्वरः स्वयं नादत्ते कस्यचित् पापं न चैव सुकृतं विभो इति वर्तते। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ईश्वरः स्वतः न करोति, किन्तु यदानीं कश्चित् शुद्धेन अन्तःकरणेन अप्रार्थितो न गोपायेत् इति तत्प्रार्थनामतिः रक्षापेक्षाम् अपेक्षते। स्वयं यदानीम् ईश्वरः स्वतः कमपि रक्षितुं न इच्छति, यदानीं जीवः यद्वा कश्चित् भक्तः ईश्वरं
ईश्वरः मे रक्षकः इति ईश्वरं प्रार्थयति, तस्य भवति नाम गोप्तृत्ववर्णम्। जी गोपायेदिति तत् प्रार्थनामतिः गोपायिता भवेत्येव, भवति भवेत् इत्येव गोप्तृत्ववर्णं स्मृतम्। जी गोप्तृत्ववर्णम् गोप्तृत्ववर्णम् अस्मिन् महालक्ष्मीतन्त्रे गोपायित्वा अप्रार्थितः न गोपायेत् इति यत् प्रार्थनामतिः भवति, ईश्वरः मे रक्षकः इति या प्रार्थना अपि भवति, तेन गोप्तृत्ववर्णं भवति, तस्य नाम गोप्तृत्ववर्णम्। स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रविश्यत्यनुरज्यते च, रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। एवं विधेभ्यः गोप्तृत्ववर्णम् यद्वा कवचादिपाठेन तेन संरक्ष्यमाणस्य फले स्वामी अवियुक्तता। एवं स्वामिना यदानीं रक्ष्यमाणः, प्रार्थितः यदानीं स्वामिनः रक्ष्यते, तदानीं केशवार्पणपर्यन्ता आत्मनिक्षेप उच्यते। आत्मनिक्षेपः केशवार्पणं, यावत् केशवार्पणपर्यन्तं तत्र तस्य रक्षापेक्षा यद्भवति, तेन रक्षा यादिशि रक्षा भवति, तेन भगवती सर्वं समर्पणम्, आत्मनः सर्वं यत्किमपि वर्तते तस्य किं फलभोक्त्वमेव मधुसूदनः त्वदीयं वस्तु गोविन्द तुभ्यमेव किं समर्पये इत्यादिवत् केशवार्पणम्। निक्षेपा परपर्यायो न्यास इति न्यास पंचांग संयुता। तो आदौ चतुर्षु उपायेषु यत् न्यासः चतुर्थः उपायः प्रोक्तम्, तस्मिन् कक्षायां मन्ये भवान् न आसीत्। जी प्रथमः विहितानां कर्मणाम् अनुष्ठानं, द्वितीयः तृतीयः योगः, चतुर्थः सन्यासः। तो सन्यासः चतुर्थः आदौ एभ्यः यथा सन्यासः परिभाष्यते तस्य पूर्वं ये षड्विधा शरणागति अनिवार्या। उत प्रातिकूल्यस्य आनुकूल्यस्य संकल्पः, प्रातिकूल्यस्य वर्जनम्, आत्म किं गोप्तृत्ववर्णे तथा किमासीत् आत्मनिक्षेप कार्पण्ये गोप्तृत्ववर्णे तथा ये षड्विधा या शरणागतिर्भवति, तस्य फलं किं भवति? स्वामी अवियुक्तता, ईश्वरेण अविनाभावः, स्वामिना सायुज्यं भवति। केशवार्पण पर्यन्तं यावत् संपूर्णं केशवे स्वस्मिन् न्यस्यति मां स्वयं, तद्दिनं यः न्यासविद्यायाः प्रकरणम् आसीत्, अत्र न्यासस्वामिन् स्वशेषं स्वभरं स्वभरत्वेन निर्भरं स्वदत्त स्वधियं स्वार्थं स्वस्मिन् न्यस्यति मां स्वयं। ये न्यास विद्या यद्यपि विशिष्टाद्वैत श्री वैष्णव संप्रदाये अस्य बहु अस्य श्री वैष्णव संप्रदाये प्रसिद्धिः वर्तते, तथापि केचित् तत्र आशयः तु एकसदृशम् एव। तद्भवति आत्मनिक्षेपः। आत्मनिक्षेपो हि नामत्र पंचांग संन्यासः। निक्षेपा परपर्यायो न्यास पंचांग संयुत न्यासत्याग इत्युक्त शरणागति इत्यपि। संन्यास एव शरणागतिः, संन्यास एव त्यागः, संन्यास एव निक्षेपः, आत्मनिक्षेपः। स्पष्टं जातम्? जी सम्पदा जातम्। ये दिवाकर महाभागा भवतां पार्श्वे ग्रन्थः वर्तते? वर्तते स्वामीचरण। अच्छा, अग्रे पठ्यताम्। उपायोऽथ चतुर्थस्ते उपायो अयं चतुर्थस्ते प्रोक्तः शीघ्रफलप्रदः अस्मिन् हि वर्तमानानां विधौ विप्रनिषेविते। पूर्वे त्रय उपायास्ते भवेयुर्मनोहरः आनुकूल्येतराभ्यां च विनिवृत्तिरपायतः। आनुकूल्य इतरः प्रातिकूल्यम्, आनुकूल्येतराभ्यां च विनिवृत्तिरपायतः। कार्पण्येन कार्पण्येनाप्युपायानां विनिवृत्तिरिहोदितः।
रक्षिष्यतीति विश्वासादविष्टोपायकल्पनम् गोप्तृत्ववर्णं नाम स्वाभिप्रायनिवेदनं सर्वज्ञोऽपि हि विश्वेशः सदा कारुणिकोऽपि सन् संसारतन्त्रवाहित्वाद्रक्षापेक्षां प्रतीक्षते प्रतीक्षते आत्मात्मीयवरन्यासो। आत्मात्मीयभरन्यासो यात्मनिक्षेप उच्यते। ये स्वाभिप्राय निवेदनं यत् प्रोक्तं गोप्तृत्ववर्णं तत्र स्वाभिप्रायः प्रार्थनादिविधो भगवान् प्रार्थितव्यः स्वयं भगवता रक्षा न क्रियते भगवता यदि प्रार्थ्यते तदानीं भवति गोप्तृत्ववर्णम् और गोप्तृत्ववर्णात् भवति आत्मनिक्षेपः संसारतन्त्रवाहित्वाद् रक्षापेक्षा प्रतीक्षते आत्मात्मीयभरन्यासो यात्मनिक्षेप उच्यते। अत्र स्वस्मिन् स्वभरत्वेन निर्भरं स्वशेषं स्वभरं स्वभरत्वेन निर्भरं स्वदत्त स्वधीयं स्वार्थं स्वस्मिन् न्यस्यति मां स्वयं। तो अत्र आत्मन्यास विद्यायां एक आत्मनेपद एकवचनं वर्तते। अत्र आत्मा आत्मीयभरन्यासः रक्षमांसे कुटुम्बे माम् आत्मानम् आत्मीयांश्च आत्मीयानां च यः भरः तस्य न्यासः आत्मनिक्षेपः। आग्रे हिंसास्तेयादयः शास्त्रे रपायत्वेन दर्शितः कर्मसाङ्ख्यादयः शास्त्रैरुपायत्वेन दर्शितः अपायोपायसन्त्यागे मध्यमां स्थितिमास्थितः रक्षिष्यतीति निश्चित्य निक्षिप्त स्वगोचरः बुद्ध्येत देवदेवेशं गोप्तारं पुरुषोत्तमम् एतावता हिंसादीनां परिवर्जनात् शास्त्रेषु हिंसादीनि अपाय इति पदेन निर्दिष्टाः सन्ति। कर्म सांख्यादयः विहितानां कर्मणाम् अनुष्ठानं सांख्य योग उपायत्वेन दर्शिता। तो उपाय सत्यागी मध्यमा स्थितिः भवति उपायमपि न समाश्रयेत्। यथा तंत्रेषु भगवान् उपायः न मन्यते उपायजालं न शिवं प्रकाशयेत् घटेन किं भाति सहस्रदीधितिः। तत्र उपायानामपि तत्र संगतिः नास्ति। उपायाः अपि न अपेक्षन्ते और अपायाः अपि न अपेक्षन्ते। तो येषां मध्यमा स्थितिः भवति षड्विधा शरणागतिः। और षड्विधायां शरणागत्यां षष्ठः आत्मनिक्षेप कार्पण्ये और किम आत्मनिक्षेप कार्पण्ये सप्तमः किं वर्तते आत्मनिक्षेपः। आत्मनिक्षेप एव संन्यासः। वैष्णवानां मते भी पांचरात्र मते और महालक्ष्मी तंत्रे आत्मनिक्षेप एव संन्यासः इति प्रोक्तम्। तो उपायापायोर्मध्ये कीदृशी स्थितिरम्यते अपायोपायनामेव क्रिया सर्वावलम्बते स्वीकारे व्यतिरेके च निषेधविधि शास्त्रियो दृश्यते कर्मणो व्यक्तम् उपायोपाय रूपता। यदि ये कर्माः अपाय उपाययोर्मध्ये स्थितिः कीदृशी भवति कि शक्रः इन्द्रः तत् अधिगन्तुं न शक्नोति। विहितं भवति अविहितं वा भवति। अपायः भवति अविहितम् उपायः भवति विहितं। तो उपाय अपायोर्मध्यगता स्थितिः कीदृशी भवति तत् इन्द्रः अधिगन्तुं न शक्नोति। यतो हि दृश्यते कर्मणो व्यक्तम् अपायोपाय रूपता। कर्म भवति उपायः उपायरूपः अपायरूपः वा भविष्यति। तो भगवती महालक्ष्मी कथयति त्रिविधा पश्य देवेश कर्मणो गहनां गतिं निषेधविधि शास्त्रे व्यस्तान् विधान् च निबोध मे अनर्थ साधनं किंचित किंचित चाप्यर्थ साधनम्।
अनर्थपरिहारं च किञ्चित् कर्मोपदिश्यते त्रैराष्ट्यं कर्मणामेवं विज्ञेयं शास्त्रचक्षुषः अपायोपायसंज्ञौ तु पूर्वराशि परित्यजेत् तृतीयो द्विविधो राशिरनर्थपरिहारकः कर्मणां प्रायश्चित्तात्मक त्रिविधं फलं भवति। गीतायामपि प्रोक्तम् अनिष्टम् इष्टं मिश्रं च त्रिविधः कर्मणां फलं भवत्यत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित्। तत्र अपाय उपाय संज्ञौ पूर्वराशि परित्यजेत्। तृतीयः द्विविधो राशि, तृतीयः या राशि भवति मध्यवर्ती सा अनर्थस्य परिहारकः भवति। प्रायश्चित्तात्मकः कश्चित् उत्पन्नान् अर्थनाशनः तमशं नैव कुर्वीत मनीषी पूर्वराशिवत् राशिवत्। क्रियमाणं न कस्मैचित् तमशं यदर्थाय तमशम् इति प्रकल्पते पदं न स्पष्टम्। तम अंशं तमंशं, तमंशं नैव कुर्यात्। क्रियमाणन परस्मै च क्रियमाणं न कस्मैचित् यदर्थाय प्रकल्पते अक्रिया वदनर्थाय तत्तु कर्म समाचरेत् एषा सा वैदिकी निष्ठा युपायापायमध्यमा अस्यां स्थितो जगन्नाथं प्रपद्येत जनार्दनम् सकृदेव हि शास्त्रार्थकृतोऽयं तारयेन्नरम् उपायापायसंयोगे निष्ठया हीयते नया अपायसंप्लवे सत्यः प्रायश्चित्तं समाचरेत् प्रायश्चित्तिर्यं सात्र यत् पुनः शरणं श्रयेत् श्रयेत्। तो अत्र प्रायश्चित्तान्तरं वृथा। अपाय संप्लवे सद्य यदि अपायानाम् अर्थात् अभिहितानाम् अतिरेकः भवति तदानीं किं कुर्यात्? प्रायश्चित्तं समाचरेत्। प्रायश्चित्तं भवति। तो प्रायश्चित्तं किं? यत् पुनः शरणं श्रयेत्। अत्र कृष्णचान्द्रायणादि प्रायश्चित्तं नाभिप्रेतं। कथं नाभिप्रेतं? कर्मणो नाम्नोऽस्ति यावती शक्तिः पापनिर्हरणे हरेः श्वपचोऽपि न कर्तुं क्षमस्तावन् किल्बिषान्। जी स्नानं पुण्यशौचवत् इति तस्य खण्डनमपि कृतः। अत्र प्रायश्चित्तान्तरं वृथा इति अनुस्मृति इत्यादि गीतायां लिखितम्। अच्छा जी संप्रदा। तो भगवतः स्मरणं यथा विष्णुमयं सर्वं यथा विष्णुमयं जगत् यथा विष्णुमयं सर्वं पाप्मा मे नश्यतां तथा। अत्र पाप्मनां कृते प्रायश्चित्तान्तरं न कुर्यात्। प्रायश्चित्तिरथ इयं सात्र यत् पुनः शरणं श्रयेत्। भगवतः शरणागतिरेव प्रायश्चित्तम्। तत्र शास्त्रे लिखितं महाभारते प्रायश्चित्तान्तरं वृथा। उपायानां यदानीं संप्लवः भवति तदानीं सद्यः प्रायश्चित्तं समाचरेत्। तत्र प्रायश्चित्तं नाम किमपि अन्यत् किमपि नास्ति, किन्तु पुनः भगवत् शरणागतिरेव प्रायश्चित्तम्। अत्रेषां विस्तरः क्वचित् भक्तिशास्त्रेषु वर्तते। अपायः अत्र नामापराधः सेवापराधः कति सन्ति? 30 अधिकाः सन्ति। सेवापराधः नामापराधः। तो एतेषां प्रायश्चित्तम् अपि पाञ्चरात्रोक्त भक्तिशास्त्रोक्तम् एव प्रायश्चित्तं भवति। तत् प्रायश्चित्तं समर्चयेत् तत्र भगवत आज्ञया यत् अनुष्ठीयते तदैव शरणागति। तादृशं वा शरणं श्रयेत् यद्वा पुनः भगवत शरणागतिः मात्रेणैव सर्वं प्रायश्चित्तं भवति। प्रायश्चित्तान्तरं वृथा। उपायानाम् उपायत्व स्वीकारे एतदेव हि अविप्लवाय धर्माणां पालनाय कुलस्य च संग्रहाय च लोकस्य मर्यादा स्थापनाय च प्रियाय मम विष्णोश्च देवदेवस्य श्राङ्गिणाः मनीषी वैदिकाचारः मनसापि न लङ्घयेत्। यथा हि वल्लभो राज्ञो नदीं राज्ञा प्रवर्तितां लोकोपयोगिनीं रम्यां बहुसस्या विवर्धिनीं लङ्घन्य किम् अग्रे लङ्घयन् शूलमारोहे तनपेक्षोपितां प्रति एवं विलङ्घयन् मर्त्यो मर्यादां वेदनिर्मितां योगिनः
प्रियोऽसौ मे मदाख्याप्यति एवं विलंघयन वर्तनाम् मर्त्यो मर्यादा वेद निर्मितां प्रियोसी न प्रियौसौ मे मदाज्ञा मदाख्याप्यति वर्तनाम् व्यतिवर्तिनाम तत्र निजाज्ञा रूप निगमा इति प्रोक्तं वेदाज्ञा वेदोक्तं तत्र भक्तिशास्त्रेषु अपि एवमेव वैदिकीं मर्यादां न लिङ्घयेत् राजन्य विप्रबन्धूनां न स्त्री किं वर्तते त्रयी न श्रुतिगोचरा राजन्य विप्रबन्धूनां स्त्री शूद्र ब्रह्मबंधूनाम विप्रबंधूनाम ब्रह्मबन्धूनां स्त्रीशूद्र ब्रह्मबन्धूनां त्रयी न श्रुतिगोचरा श्रुतिगोचरा इमे वेदबाह्या सन्तः इत्यपि वेदैः न मर्यादितम् एभ्यः वैदिकानाम् अनुष्ठानं न क्रियते गायत्र्यादिमन्त्राणां जपः न क्रियते इत्यपि वैदिकी मर्यादा वर्तते तो यदि ये गायत्री यद् वैदिकानां मन्त्राणाम् अनुष्ठानादौ ये अनधिकृताः तथापि ते कुर्वन्ति तच्च उल्लङ्घनं तेनपि भगवतः व्याकोपः एव तावत् भवति अतीत्य सकलं केशम अच्छा उपायत्व ग्रहः तत्र वर्जेन मनसा सुधि उपायानां वर्जनं कथं भवति तत्र वैदिकीं मर्यादाम् अनुल्लङ्घयन्नेव उपाये अपायस्तु गर्हितत्वात् सञ्जीव तेषां वर्जनं तु स्पष्टमेव तो उपायत्व ग्रहस्तत्र वर्जयन् मनसापि उपायत्व ग्रह वर्जयन् यदि अपाम सोम अमृता भूवम् यज्ञादो सोमं पीत्वा इदानीं वयम् अमृताः इत्यादि गर्वः मा भूत् नो चेत् तत्र कार्पण्ये बाधा आयाति तेन भगवत् शरणागतिर्न भविष्यति अतएव उपाय आग्रह अपि वर्जयेत् चतुर्थम् आश्रयन्नेव चतुर्थात्र संन्यास इत्यस्य विपेक्षया चतुर्थ उपायः संन्यासः आश्रयन्नेवम् उपाय शरणाश्रयम् अतीत्य सकलं क्लेशं संविशन्त्यमलं पदम् अपायोपाय निर्मुक्तां मध्यमा स्थितिमा स्थिता शरणागति रग्रैषा संसारार्णवतारिणी इदं शरणमज्ञानम् इदमेव विजानताम् शरणागतिरग्र्यैषा संसारार्णवतारिणी किं नाम शरणागतिः उपाय विनिर्मुक्ता या मध्यमा स्थितिः वर्तते तस्याः स्थितेर्नाम शरणागतिः इदं तितीर्षता पारम् इदमानन्त्यमिच्छतां प्रायश्चित्त प्रसंगे तु सर्वपाप समुद्भवे ये मामेकां देवदेवस्य महिषीं शरणं श्रयेत् तो यदि एवं न शक्यते एक अपरः कश्चित् उपायः अपि भगवत्या निर्दिष्टं ये परमिदम् आनन्त्यम् इच्छताम् अस्य पारम् अस्य संसारसागरस्य पारम् इच्छताम् और आनन्त्यम् इच्छताम् और यदि प्रायश्चित्त प्रसंगः पापसमुद्भवः प्रायश्चित्त प्रसंगः भवति तदानीं किं कुर्यात् मामेकां देवदेवस्य महिषीं शरणं आश्रयेत् तदानीं मम महालक्ष्मीरेव शरणापन्ना भूयात् उपायाद् विरतः शश्वन् मां चैव शरणं व्रजेत् उपायं नाश्रयेत् अपायं तु पूर्वमेव परिहरेत् केवलं मम शरणागत अत्र भगवत शरणागतिः और भगवत्याः शरणागति शक्तिमतः शरणागति इत्यत्र किञ्चित् भेदः वर्तते यदानीम् अपायानां बाहुल्यं भवति अपायानां बाहुल्ये सति भगवत्याः शरणापन्ना भूयात् साक्षात् परमे भगवतः नहि तदनुत्कृत्याखिलं पापं तनुकृत्या अपनोति नरः शनैः अथोपाय प्रसक्तश्च भुक्त्वा भोगाननामयान् अन्ते विरक्तिमासाद्य विशते परमं पदम् अनेन किं भविष्यति यदि साक्षात् भगवतः शरणापन्नः न भवति भगवत्याः शक्तिमतः
शरणागति स्थाने शक्तिरेव तावत् शरणागतः भवति, तेन किं भविष्यति? तनुकृत्य किल पापं, पाप्मा तनु भवन्ति, न्यूनं भवति, पाप्मना नाशः भवति और माम् आपनोति, मां भगवतीं प्राप्। आदौ भगवत्याः सायुज्यं भवति, यतो हि भगवती भगवतः अविनाभावभूता, अतएव भगवत्प्राप्तिश्च जायते। अथोपाय प्रसक्तस्य भुक्त्वा भोगाः अनामयम्। अथ उपाय प्रसक्ता यः भवति स भोगान् भुक्त्वा, यहापि श्री सुंदरी सेवन तत्पराणां भुक्तिश्च मुक्तिश्च करस्थ एव इत्यादिवत् यहापि उपाय प्रसक्तश्च भूत्वा अनामयान् भोगान् भुक्त्वा अन्ते विरक्तिमास्तदनन्तरं ते तं भुक्त्वा न ये किं वर्तते, इह लोके सुखं भुक्त्वा अन्ते चापि परां गतिम्। उपाय प्रसक्तश्च अनामय भोगान् अनामयान् भोगान् भुक्त्वा अन्ते विरक्तिमासाद्य, ये अनामयान् भोगान्, ये अस्य भगवत्याः शरणापन्नाः, ते ये तेषां भोगे भोगे रोगभयं तत्र न भवति। और ये किं सुखतः क्रियते धावति रोगः, तद्वत् तत्र अनामयान् भोगान् भुक्त्वा अन्ते विरक्तिमासाद्य तदनन्तरं वैराग्यं भवति, तदनन्तरं परमं पदं प्राप्नोति। उपाय सुकरः यो सोऽयं दुष्करश्च मतो मम शिष्टैर्ये सुकरः और दुष्करश्च भवति। ये सुकरः नाम ये भगवत्या अनुग्रहीता, भगवता अनुग्रहीता तेषां कृते सुकरः, ये भगवत ये नानुग्रहीता तेषां कृते दुष्करः। शिष्टैर्निषेव्यते सोऽयम् अकाम हतचेतनैः अकामैश्च सकामैश्च तस्मात् सिद्ध्यर्थमात्मनः। अर्चनीया नरैः शश्वत मम मंत्रमयी तनुः। शिष्टैः निषेव्यते सोऽयम् अकामहत चेतनैः अकामैरपि सेव्यते सकामैरपि सेव्यते तस्मात् आत्मनः सिद्ध्यर्थं नरैः शश्वत मम मंत्रमयी तनु अर्चनीया। शश्वत निरंतर प्रविश्य विधिवत दीक्षां गुरोर्लब्ध्वार्थसम्पदः मन्मैरर्चैर् मंत्रैर्मामिकां मान्त्रिकीं तनुम्। मांत्रिकीं तनु, तो भगवत्याः मंत्रात्मकं यः विग्रहः तस्य अर्चना क्रियते। स्थूलं शरीरं मूर्तं विग्रहादौ मूर्ति इत्यादौ भवति स्थूलं शरीरं। मंत्रमयः बीजाक्षर इत्यादि रूपं तद्भवति भगवत्याः सूक्ष्मं शरीरं। वासनात्मकं भवति कारणं शरीरं, येन भगवतः भगवत्याः आत्मनश्च ऐक्यं विभाव्यते, तस्य भवति नाम कारणं शरीरं, वासनात्मकं शरीरं। तो एवं विधिवत दीक्षा गुरोर लब्ध्वा, विधिवत दीक्षां लब्ध्वा अर्थसंपदं लब्ध्वा मंत्रमयैः मंत्रैः मां मम मांत्रिकीं तनुम् अर्चयेत् इति पंचरात्रसारे लक्ष्मीतंत्रे रहस्योपाय प्रकाशो नाम सप्तदशोऽध्यायः। ओम नारायणः परो व्यक्तादण्डमव्यक्तसम्भवम् अण्डस्यान्तस्तु मे लोकाः सप्तद्वीपा च मेदिनी। ओम किंचित् शिवार्गमणि दीपिका अवलोक्यते। भवतां ग्रन्थः वर्तते? न वर्तते स्वामी चरण। अच्छा, तो तथैव श्रूयताम्। अत्र क्रमनियमः वादिपक्षे क्रमनियमः न युक्ता इति। तथात्वे विचारयोः श्रुत्यादिप्रमाणं नोपलभ्यते। ततः क्रम ब्रह्मविचार कर्म ब्रह्मविचारयोः क्रमनियमो न युक्ता इति यदि श्रुत्यादिप्रमाणं न संभवति तदा खलु तथात्वं स्यात्। इदानीं वादिना आशंक्यते अत्र श्रुतिप्रमाणं नास्ति। ब्रह्मविचार कर्मविचारयोः क्रमनियमविषये श्रुतिप्रमाणं नास्ति, श्रुत्यादिप्रमाणं नास्ति।
अत्र सिद्धान्ती ब्रूते यदि श्रुत्यादि प्रमाणं न संभवति तदा खलु तथात्वं स्यात्। विद्यां च यस्तद्वेदो वयं सः तेन इति ब्रह्मवित् पुण्यकृत्य सत्येन लभ्यस्तपसा येष आत्मा सम्यक् ज्ञानेन ब्रह्मचर्येण नित्यम् इत्यादि अज्ञानकर्मसमुच्चयवादिनी श्रुतिरुपलभ्यते। ततः कर्मज्ञानयोर्मोक्षैकफलत्वात् तद्विश्वा मोक्षैकफलत्वात् पुरुषः स्वयमेव प्रवर्तते। ततो न अनिबन्धनो विचारः। अत्र विचारः इति अनिबन्धनो विचारः अनिबन्धनो विचारः ननु श्रोतव्य इति वाक्येन वेदान्तश्रवणं साक्षात् विधीयत इति चेत् न विधित्वप्रयोजकरूपसम्पत्त्यभावात्। तथा हि वेदान्तश्रवणं नापूर्वविधिगोचरः प्राप्तत्वात्। तत्र प्राप्तविधिः वर्तते, अपूर्वविधिः नास्ति। वेदान्तश्रवणे आत्मा वा हरे श्रोतव्य इत्यादि प्राप्तिश्च वेदान्तश्रवणम् विषयोपपत्तौ अवगति साधनम विषयोपात्त अवगति साधनम भवति प्राप्तिः शास्त्रश्रवणत्वाद् वैद्यशास्त्रश्रवणवत् इत्यादिभिः। शास्त्रश्रवणात् वैद्यशास्त्रश्रवणवत् इत्यादिभिः। अत्र श्रवणादित्यादिभिः न चास्य नियमविधिगोचरत्वं भवघातादिवत् भव अवघातादिवत् कस्यचित् दृष्टफलस्य उपायान्तरस्य अप्राप्तेः। अत्र ये परिसंख्यान विधि भवति, अपूर्व विधिर्वा भवति और अपरः का प्राप्त विधिर् नित्य विधिर्वा भवति, अस्य मीमांसा भविष्यति इति वाक्येन वेदान्तश्रवणं साक्षात् विधीयत इति चेत् न। साक्षात् विधानम् अत्र नास्ति। यदि एवं विधा श्रुतिः आदौ आशंकते यदि एवं विधा श्रुतयः न सन्ति इति वादिना प्रोक्तं, तथा ते विचारयोः श्रुत्यादिप्रमाणं न उपलभ्यते। ततः कर्मविचारयोः क्रमनियमो न युक्तः। अत्र एवं स्यात्, एतत् एवं स्यात् यदि प्रमाणं श्रुतिप्रमाणं न संभवति च पश्चात् श्रुतयः उदाह्रियन्ते। यदि ग्रन्थं विना अस्य बहु क्लिष्टं भविष्यति। अतो अपूर्व प्रयुक्ता धर्माः न यजि प्रयुक्ता इति सप्तमाद्ये व्यवस्थापितत्वाद् असम्भवः। यः पठितम् अस्माभिः। अंगांगित्वम् अपि एकैकं कृत्वा निरस्तम्। कथमेतत् संगच्छते इत्यपि पठितमासीत्। अद्य ये केवी कृष्णन् जी नागतः। अद्य न अच्छा अच्छा। प्राग विविदिशन्ति वाक्यस्य लब्धो अच्छा किं पुनरपि प्रमाणोपन्यासेन किं लभ्यत इति शंका निराकरणार्थम् आह। ततः यत् विद्यां च और अपरः सत्येन लभ्यस्तपसा येषात्मा
सम्यक् ज्ञानेन ब्रह्मचर्येण नित्यम् इत्यादि श्रुतीनाम् उदाहरणेन किं भविष्यति इति पुनः पुनरपि प्रमाणोपन्यासेन किं लभ्यत इति शङ्का निराकरणार्थम् आह ततः कर्मज्ञानयोरिति। ततः कर्मज्ञानयोर्मोक्षफलत्वात् तद्विचारः कर्मज्ञानयोर्मोक्षफलत्वात् तद्विचारः तद्विचारयोरपि क्रमनियमो युक्तः। यतो हि कर्मस्य अपि तत्र द्वारपक्षे कर्मस्य चित्तशुद्धिद्वारेण ज्ञानजनकत्वं न स्वीकृतम्। अत्र एकः पूर्वपक्षः उत्तरपक्षः सिद्धान्तः एवं अत्र शास्त्रार्थः चलति। तो कर्मज्ञानयो इति कर्मज्ञाने विविदिशन्ति वाक्यलब्धो जन्मांतर अनुष्ठित कर्म साधारणः चित्तशुद्धि विविदिशा वेदांत शुश्रूषा गुरु सद्गुरु लाभः श्रवण मनन संपादन द्वारा उपासना रूप ज्ञानानुष्ठाने प्रवर्तकस्तस्य क्रमसमुच्चयो दर्शितः। अत्र द्वारेण अत्र वर्तते चित्तशुद्धि विविदिशा वेदांत शुश्रूषा सद्गुरुलाभः श्रवण मनन संपादन द्वारा उपासना रूप ज्ञानानुष्ठाने। अत्र ज्ञानम् एव उपासनम् उपासनायाः मनोव्यापार रूपत्वं तत्रापि तस्य कर्म सामान्यत्वात् उपासना कर्म इत्यनयोः ऐक्यम् एव तावत् तत्र स्वीकृतं। प्रवर्तकः तस्य क्रमसमुच्चयो दर्शितः। प्राक् पुरा यदानीं यज्ञेन तपसा नाशकेन और पुरा तमेतं वेदानुवचनेन तमेतं वेदानुवचन विज्ञाय ब्राह्मणा विदिशन्ति इत्यादिषु येषां क्रमसमुच्चयः दर्शितः। इह नाम अस्मिन् विद्याञ्च यस्तद्वेदो भयं स्वा इत्यादि मंत्रेषु मंत्रे इह तु ज्ञानानुष्ठानकाल एव अनुष्ठेयैः कर्मभिः तस्य समुच्चये श्रुतिरुपन्यस्यते। ये चकारेण एभ्यः कीदृशार्थः स्वीकृतम् उपनिषदाम् इति अस्माकं मते विद्या भवति उपासना, अविद्या भवति कर्म। शांकरभाष्ये रामसलाई महाभागा शांकराद्वैतमते विद्या भवति उपासना और कर्म अविद्या इति पदेन कर्म निर्दिश्यते। विद्याञ्च यस्तद्वेदो भयं सः अविद्यया मृत्युं तीर्त्वा विद्यया अमृतमश्नुते। एभ्यः शिवार्कमणि दीपिकाकारेण ये विद्या अविद्या इति पदेन मन्ये उपासना एव तावत् स्वीकृतम्। अविद्यया मृत्युं तीर्त्वा इह तु ज्ञानानुष्ठानकाले एव अनुष्ठेये कर्मभिः प्रतिपादयन्ति ज्ञानान् अनुष्ठानकाले कर्मानुष्ठानं बोधयति। अत्र कर्मानुष्ठानम् इति तत्र उपासना इति निर्दिष्टम्। ज्ञानानुष्ठानं कर्मानुष्ठानम् उपासना एव। एवम् आत्मेत्येव उपासीत इत्यादिभिः तत्र उपासीत जानीयात् इति अर्थः कृतम्। प्राचीन कर्मभिः उपासनानुष्ठान प्रवृत्ति प्रतिबंधक दुरित निवृत्तावपि तत्र प्रवृत्तस्य अपाय अप्रायणम् अहरहर अनुवर्धनीयायाम् उत्तरोत्तरं विशदीकरणीयायां च तस्यां तदनुवृत्तौ तद्विशदीकरणे च प्रतिबंधकतया स्थितं तत्काल एव प्रामादिकतया जातं वा दुरितजातं संभवति। प्राचीन कर्मभिः उपासना अनुष्ठान प्रवृत्ति प्रतिबंधक दुरित निवृत्ताउ अपि तत्र प्रवृत्तस्य अप्रायणम् अहरहर अनुवर्तनीयायाम् उत्तरोत्तर विशदीकरणायां च तस्यां तदनुवृत्तो तद्विशदीकरणे च प्रतिबंधकतया स्थितं काल एव प्रमादादिकतया जातं दुरितजातं संभवति। स्पष्टम्? जी स्वामी जी। ये कूपनिखानक न्यायेन अत्र भवति। कूपनिखानकाः तत्र यदानीं धूलि इत्यादिभिः आवृता भवति, मलाक्तः जायते धूल्यादिभिः आवृता भवति, तो
तो धूल तत्र कूपं निखनन् तस्मात् यत् जलं निर्गच्छति तेन स्वयं सः पवित्रः भवति। एवमेव जी अनुष्ठीयमानेभ्यः एव तत्र दुरितनिवृत्तिर्भवति। जी तत् सर्वम् उपासनाकालानुष्ठितेन कर्मजातेन। तो अत्र विद्यया अर्थात उपासना काले समकालिकं यत् अनुष्ठानं भवति कर्मणां तेन मृत्युं तरति। तेन मृत्युं तीर्त्वा ततो निर्विघ्नम् अविच्छिन्नानुवृत्तया प्रतिदिनोपचीयमानया विद्यया मुक्तिं प्राप्नोति इति तस्य अर्थः। इति तस्य अर्थः। अत्र एभ्यः यादृशः अर्थः ऊहितं तादृश एव ऊहनीयम्। जी विद्यांचस्तद्वेदो भयं सः अविद्यया मृत्युं तीर्त्वा। अविद्यया मृत्युं कथं तरति? अनुष्ठान उपासना काल अनुष्ठितेन कर्मजातेन मृत्युं तीर्त्वा। जी निर्विघ्न ततः निर्विघ्नम् अविच्छिन्न अनुवृत्त्या प्रतिदिनोपचीयमानया विद्यया मुक्तिं प्राप्नोति। तस्य अर्थः अस्य श्रुतेः। अत्र भिन्नः अर्थः कृतम्, अतएव येषां क्रमे यादृशो अर्थः स्वीक्रियते तादृश एव अत्र सुसङ्गतम्। समनन्तर उदाहृतमन्त्रयोरपि उक्तरूप एव ज्ञानकर्मसमुच्चये तात्पर्यम्। तदनन्तरं किमुदाहृतं? ब्रह्मवित् पुण्यकृच्च भयं सा तेन इति ब्रह्मवित् पुण्यकृच्च। अत्र पुण्यकृत ब्रह्मवित्, अत्र वेद ब्रह्मवित् नाम ज्ञान और पुण्यकृत कर्म। जी तदनन्तरं या श्रुति उदाहृता तस्य ज्ञानकर्मसमुच्चये तात्पर्यम्। इदं विद्यानुष्ठानप्रवृत्तिप्रतिबन्धकतया समारब्धविद्यस्य विद्यानुष्ठानानुवृत्त्यादिप्रतिबन्धकदुरितनिवर्तकतया च विद्योपकारककर्मद्वैविध्यं विहितत्वाच्चाश्रमकर्मापि ब्रह्मसूत्रे अस्मिन् वर्तते तृतीये साधनाध्याये। तो अनुवृत्त्यादि प्रतिबंधक दुरित निवर्तकतया च विद्योपकारक कर्मद्वैविध्यं विहितत्वाच्च आश्रम कर्मापि। कर्मद्वैविध्यं ब्रह्मविद पुण्यकृच्च और ब्रह्मवित्। सत्येन लभ्यस्तपसा येष आत्मसः तेन एति। अच्छा, तेन इति द्वितीया श्रुतिः तेन इति ब्रह्मविद पुण्यकृच्च। तृतीया श्रुतिः सत्येन लभ्यस्तपसा येष आत्मा। तृतीयाधिकरणे भाष्य एव स्पष्टी भविष्यति। एवं चाद्यप्रकारकर्मणां जन्मान्तरीयसाधारणत्वेपि द्वितीयप्रकारकर्मणां विद्यानुष्ठान दिवसेषु अनुष्ठेयत्वात् तदर्थं धर्म ब्रह्मविचारयोः कर्तव्ययोर्विद्यानुष्ठानारम्भात् प्रागपि श्रवणादिकालेषु अवश्यानुष्ठेयानां कर्मणाम् अनुष्ठानसिद्धये धर्मविचार प्राथम्यम् अर्थात् आपततीति विचारयोः क्रमनियमसिद्धि उपयोगित्वात् विद्यानुष्ठानकालानुष्ठेय कर्मसमुच्चये प्रमाणदर्शनं कृताक्षेप समाधानाय कल्प्यत एव इति। तत्र प्रमाणदर्शनेन श्रुति इत्यादि उदाहरणेन किम्? पुनः एकवारं तु क्रमनियम इति पक्षः निरस्तः। तो पुनः श्रुतीनाम् उदाहरणं किमर्थं क्रियते भवता इति शंका स्यात् चेत् एवम् आद्यप्रकारकर्मणां जन्मान्तरीयसाधारणत्वेपि द्वितीयप्रकारकर्मणां विद्यानुष्ठानादिषु अनुष्ठेयत्वात्। तत्र विद्यायाः अनुष्ठानादौ अवसेषु किं वर्तते? द्वितीयप्रकारकर्मणां विद्यानुष्ठानदिवसेषु यावत् विद्यायानुष्ठानं भवति तावत् अनुष्ठेयत्वात् कर्मणां धर्मब्रह्मविचारयोः कर्तव्ययोः विद्यानुष्ठानारम्भात् प्रागपि श्रवणादिकालेषु अवश्यानुष्ठेयानां कर्मणाम् इति श्रवणादिकालेषु अपि तत्र कर्माणाम् अनुष्ठानं भवति। यतो अस्माकं मते तु स्मार्त आगमिकरीत्या सांप्रदायिकरीत्या श्रवणादिकं भवति। जी
उपायनपाणिः दधि पूर्णं पात्रं मंगलद्रव्य पूर्णं पात्रं दधि सर्षप और किं भवति दुर्वादि पात्रं पात्रहस्तः पात्रम् आदाय शिष्यः गुरोः समीपं गच्छेत् अधीः भगवो ब्रह्मेति इति उपसदनवाक्यं तत्सर्वम् उपनिषत्सु एव परिमितं किन्तु प्राचां येषां पूर्ववर्तिनः येषु कश्चित् अनुष्ठान विद्या अनुष्ठान सिद्धये कर्मणाम् अनुष्ठान श्रवणादिकालेषु कालेषु अवश्य अनुष्ठेयानां कर्मणाम् अनुष्ठानसिद्धये तत्र तन्त्रसारे भवता लिखितम् आसीत् स्मर्यते विद्याव्रतं जी तत्र षाण्मासिकं विद्याव्रतं भवति जी तन्त्रसारे विद्याव्रतं गुरो सकाशात् दीक्षाम् आदाय पुरश्चरणं तस्य पुरः विद्यायाः दीक्षायाः अनन्तरं यत् आचरणं भवति शौचस्नान इत्यादि तत्पूर्वकं यत् अनुष्ठानं भवति तस्य नाम भवति विद्याव्रतं तत्र षाण्मासिकं तु न्यूनमेव स्यात् षाण्मासिकं त्रैमासिकं तत् भवान् अपि आसीत् तन्त्रसार इत्यस्य पाठे रामसलाई महाभाग विद्याव्रतस्य तत्र ऐकाहिकम् अपि भवति जी जी किन्तु विद्याव्रतम् अवश्यमेव अनुष्ठेयम् जी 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 अत्र येषां पूर्ववर्तिषु आचार्येषु तत्र श्रवणादिकालेषु अवश्यानुष्ठेयानां कर्मणां श्रवणादिकाले कर्मणाम् अनुष्ठानम् अनिवार्यम् आसीत् तेषाम् अनुष्ठानसिद्धये धर्मविचारप्राथम्य मर्यादा आपतति अतएव ब्रह्मविचारात् पूर्वं धर्मविचारः स्यात् जी इति विचारयोः क्रमनियम सिद्ध्युपयोगित्वात् विचारकर्म ब्रह्म विचारयोः क्रमनियमे अस्य समर्पकत्वेनैव तत्र सिद्ध्यर्थं क्रमनियम सिद्धौ उपयोगित्वात् विद्यानुष्ठानकाल अनुष्ठेय कर्म समुच्चये विद्यायाः अनुष्ठानकालेऽपि कर्मणां केषाञ्चित् कर्मणाम् अनुष्ठानं विधीयते समुच्चये प्रमाणप्रदर्शनं कृत प्रमाणप्रदर्शनेन किं भवति कृताक्षेप समाधान पुरा यत् क्रमनियमः न युक्त इति यत् आक्षेपः कृतं वादिना तस्य समाधानाय कल्प्यत एव तस्य समाधानाय विद्यांच स्तद्वेदो भयगुंसः तेन इति ब्रह्मवित् पुण्यकृत च सत्येन लभ्यस्तपसा येष आत्मा सम्यक् ज्ञानेन ब्रह्मचर्येण नित्यम् इत्यादि श्रुतीनां ज्ञानकर्म समुच्चयवादिने श्रुतिरुपलभ्यते और वादिना कृत आक्षेपस्य समाधानाय यत् अस्माभिः श्रुतयः उदाह्रियन्ते तत् समीचीनम् एव श्लिष्टतरम् इति सिद्धान्ति अत्र केवलं पूर्वपक्ष उत्तरपक्ष सिद्धान्त इति मनसि निधाय एव ध्येतव्यम् पुरुषः स्वयमेव प्रवर्तते ततो न अनिबन्धनो विचारः नानुबन्धनः अर्थात् साक्षात् ब्रह्मविचारः धर्मविचारस्य पूर्ववृत्तं विना ब्रह्मविचारे प्रवृत्तिः न संभवति एतावता सिद्धान्तः अग्रे अस्य विप्रतिपत्ति ननु श्रोतव्य इति वाक्येन वेदान्तश्रवणं साक्षात् विधीयत आत्मावारे श्रोतव्यो मंतव्यो निधिध्यासितव्यः अत्र एवं तो नैवीतं कि श्रोतव्यः ये पूर्वमीमांसा वेदाध्ययनपूर्वकम् अर्थज्ञानपूर्वकं विचारे ब्रह्मविचार धर्मविचारानन्तरं ब्रह्मविचारः कर्तव्यम् इति आत्मावारे श्रोतव्यो मंतव्यो निधिध्यासितव्यः इति तत्र केवलं मन्त्रे उदाह्रियन्ते सम्पूर्णं प्रकरणं न उदाह्रियते अस्य वादिनः या शंका क्रियते साक्षात् विधीयते इति चेत् तत्र अनिबन्धनः विचारः अत्र विधीयते इति चेत् विधित्वप्रयोजकरूपसम्पत्त्यभावात् तथा हि वेदान्तश्रवणं
नापूर्वविधिगोचरम्। इदानीं वेदान्तश्रवणं यत् विधीयते श्रोतव्यः तत्र तस्मिन् अपूर्वविधिगोचराः नास्ति और अन्यत् कति विधा भवन्ति विधयः? अपूर्वविधि, परिसंख्यानविधिः, विधयः कति सन्ति? प्राप्त विधि, परिसंख्या विधि, अपूर्व विधि, अपूर्व विधि पंच षड्वा भवन्ति स्वामिपद। लौगाक्ष्य भास्करे सन्ति विधिः। परिसंख्या विधि, किञ्च अपूर्व विधि, परिसंख्या विधि, प्राप्त विधि, मम स्मृतं नास्ति स्वामिपद। अनेके विधयः भवन्ति स्वामिपद। किमपि अर्थसङ्ग्रहे तत् कदाचित् पठितमासीत्। अत्र वर्तते विधिः। तत्र विधयः शास्त्रोक्तव्यवस्था प्रवर्तकज्ञानविषयो धर्मः। जी जी। विधायक धर्मविधा तत्र पुरुषार्थप्रवर्तकवाक्यं वा। जी जी। अज्ञात ज्ञापकार्थो वेदभागः, अज्ञातार्थ ज्ञापको वेद, अप्राप्त प्रापको विधि वैदिकः। जी जी जी। वैदिकाः। शब्द भावना विधिरिति भाटा, नियोगो विधिरिति प्राभाकरा, इष्ट साधना बोधक प्रत्यय सम अभिव्याहृत वाक्यम इति तार्किकादय। जी जी। विधिः इति पदेन भिन्नं भिन्नम् अर्थः गृह्यते। अप्राप्त प्रापको विधि इति वैदिकाः। जी जी। तत्र अपूर्व विधि नास्ति, नियोगः नास्ति और अस्मिन् आत्मा वा अरे श्रोतव्यो मंतव्यो निदिध्यासितव्यः अस्मिन् विधिः तादृशी नास्ति। ये वादिना आशंक्यते तत् श्वः अध्येष्यामः। स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधितविविधभूषं दक्षिणामूर्तिमीडे। अद्य ग्रहणस्य सूतकं नास्ति, श्रीचक्रार्चनं तु शक्यते इदानीं? जी स्वामिपद, कर्तुं शक्यते। भवता प्रत्ययं क्रियते? हाँ जी स्वामिपद, अहं पौर्णमासी तु मया श्वः अनुष्ठिता, ह्यः अनुष्ठिता स्वामिपद। अच्छा, इदानीं नास्ति किम्? रात्रौ मम दृष्ट्या तु नास्ति स्वामिपद। नहीं, इदानीं चन्द्रोदयात् इदानीम् अस्ति स्वामिपद, अस्ति। इदानीं वर्तते। कति घटिकापर्यन्तं? दिवाकर महोदय प्रमाणम। दिवाकर जी, सूर्यास्तात् किंचित काल पूर्वं यावत् अच्छा पूर्णिमा वर्तते प्रतिपदा आरभ्यते। चलो, उदयातिथि तु सूर्यास्तपर्यन्तं भविष्यति। उदयातिथि पूर्णिमा अस्ति। अच्छा, तो अस्य कश्चित् मोक्षः मुक्तं दृष्ट्वा तत्तु नास्ति, तस्य अपेक्षा अद्य नास्ति। जी वर्तते वा? न, अपेक्षा न वर्तते। स्पर्श ग्रहणस्य स्नानादिकं विधीयते, यतोहि सूतकं नास्ति। अच्छा, यत्र ग्रहणं दृश्यते तत्र अन्यत्र प्रणम्यन्ते स्वामी। कोटसः प्रणामः स्वामिपद।